संसिद्धिं कां गतिं कृष्ण गच्छति कच्चिन् पार्थनैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृतस्य दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचीनां श्रीमतां गेहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म संसिद्धः ततो याति परां गतिं तपसि भवति योगी ज्ञानयोगी मतो गजः कर्मेभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन योगिनामपि सर्वेषां मत्कलेनान्तरात्मना श्रद्धावान् भजते यो मां समेकं समोमनः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। श्रीपरमात्मने नमः। ज्ञानयोगः श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समवगं मां यथा ज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्मानेनैव भूयत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चित् जगति सिद्धये ये भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवं प्रलयस्तथा मत्तं परतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव तपोमस्तु कौन्तेय प्रभास्मि शशियोर्योः प्रणवः सर्ववेदेषु शब्दके पौरुषं नृषु पुण्यो दन्तमानवान् मां प्रपद्यते वासुदेवः सर्वमिति समात्मा सुदुर्लभः कामैस्तैर्हृतज्ञानाः प्रपद्यन्ते न देवताः तं तं धियमस्ताय सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तवस्तु फलं तेषां तद्भवत्यल्पमेधसाम् देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्ति लोको मामजमव्ययम् वेदाहं समतीतानि
मामेकं